श्रीगणेशाय नमः। श्रीवेदपुरुषाय नमः। अथ संक्षिप्तरुद्रीपाठः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्रे त्रिष्टुप्जगत्यनुष्टुप् सह बृहत्युष्णिहा ककुप्सूचिभिः सम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च खट्पदाः विच्छन्दाजाः सछन्दाः सूचिभिः सम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृतः सह प्रेमारेखयः सप्तदेव्याः पूर्वेखां पन्था मनुदिश्य धीरा अन्वालेभिरे रथ्यो नरस्मिन् जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरे कन्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिणो यज्ञे कृण्वन्ति विदथे खुधीराः यदपूर्वं जक्ष्यमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोतात्तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजो गुंखि यस्मिन् प्रतिष्ठिता रथनाभाविपाराः यस्मिश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वा निवजन्मनुख्या नेनीयते हि शुभ्रेवार्जिन इव हृत्प्रतिष्ठं जदजिरञ्जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशेरेखा पुरुषः सहस्राक्ष्यः सहस्रपात् स भूमिगुं सर्वतस्पृत्वात्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्य सानोज्जदन्ये नातिरोहति एतावानस्य महिमातो जायांश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोस्येहा भवत्पुनः ततो बिख्वं व्यक्रामत्सासनानसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहूतः संभृतं पृखदाज्यम् पशुस्ताश्चक्रे वायव्या नारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वहूतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्माद्दजायत तस्माद्दस्वा अजायन्त ये केचो भयादतः गावो ह जज्ञिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्यारिखजश्च ये
यत्पुरुखं व्यदधुः कतिधाप्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमूरु पादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य यद्वैश्यः पद्भ्याङ्गुंशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोर्द्यौः समवर्तत पद्भ्यां भूमृदिशः श्रोत्रात् तथा लोकान् अकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवाज्यदज्ञन्तन्वानान् अबध्नन् पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्न ते हनाकं महिमानः शचन्त यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संभृतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विददद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णन्तमशः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवना निविश्वा यो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्त्वेवं ब्राह्मणो विद्या तस्य देवा असन्वसे श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निखाण मुम्म इखाण सर्वलोकम् इखाण हरिः ॐ ॐ भू ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यामुत ते नमः जाते रुद्रशिवात्तनूरघोरा पापकासिनी तया नस्तन्वा सन्तमया गिरिसन्ता भिचाकसीः जामिखुं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताङ्कुरुमा हि गुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत अद्य वोच्यदधिवक्ता प्रथमो देव्योऽभिखक अहिश्च सर्वाञ्जम्भयंस सर्वाश्च जातु धान्योद्धराचीः पराशुव असौ च स्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखा गुंहेड ईमहे अशौजो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राख्याय मीडुखे अथौजे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोर्राज्ञोर्जाम् जाश्च ते हस्त इखवः पराता भगवो बप विजन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्यस्य जा इखव आभुरस्य निखङ्गधिः
जाते हेत्रिमी दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् मृणोक्तो विश्वतः अथौज इखुदिस्तवारे अस्मन्निधेहि तम् अवतत्य धनुष्टगुं सहस्राक्षसते खुदे निसीर्य सल्यानां मुखा शिवो नः शुमना भव नमस्त आयुधायानातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो बधीः पितरं ओतमातरं मानः प्रियास्तन्नो रुद्ररेरिखः मानस्तोकेतनये मान आयुक्षिमानो गोखुमानो अस्वैखुरीरिखः मानो वीरान्युद्रभामिनो वधीर्हविखमन्तः सदमित्वा हवामहे ॐ स्वः ॐ भुवः ॐ भूः हरिः ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ पयः पृथिव्यां पय ओषधीकुपयो दिव्यन्तरिक्षे पयोद्धाः पयस्वतीः प्रदिशः सन्तु मह्यम् ॐ विष्णोरराटमसि विष्णोः स्नप्तैस्थो विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा ॐ अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ शिवो नाम शिशुवधितिस्ते पिता नमस्ते अस्तु माहि गुंसीः निवर्त्ययाम्या युखे नाद्याय प्रजननायरा यस्पोखाय सुप्रजास्त्वाय सुवीर्याय ॐ विश्वानि देव सवितर्दुरितानि पराशुव यद्भद्रं तन्न आशुव ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्ति ओषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ सर्वेखां वा एकवेदाना गुंरसो यस्साम सर्वेखां मे वैनमेतद्वेदाना गुंरसेनाभिखिञ्चति ॐ शान्तिः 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 सुशान्तिर्भवतु
सर्वा अरिष्टसु शान्तिर्भवतु। नमः पार्वतीपतये हर हर महादेव शम्भो। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अनेन कृतेन श्री रुद्रीपाठसहित रुद्राभिषेककर्मणा श्री भवानी शंकर महारुद्रः प्रियतां न मम। श्री सांब सदा शिवार्पणमस्तु। हर हर महादेव हर हर महादेव हर हर महादेव शंभो। ओम